ॐ श्री गुरुभ्यो नमः। हरि ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् एकोनविंशं दशकं प्राचेतसकथानुवर्णनम्। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत् भवत्तपस्याभिरतादशापि ते पयोनिधिं पश्य ममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य परः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवतात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभिः भुजाभिरष्टाभिरुदञ्चितत्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वन्दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तक्षणा च मां प्रयास्यते न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतान् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्टे कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैः स्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदथा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूरिषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोके भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं वदन्ते इन्द्रत्वदुष्कर्षकृतादमर्षात् ववर्षणास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीं
अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीक्षो भरदोग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्मशीतिस्तव शेषपुत्रा तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्ना महीमहीनात्मरसाभिलीनः शयूवृतङ्गो मृगकाकचर्याम् चिरञ्चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम् मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमानम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोदरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिबन्धिरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करणाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये
जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे। गुरोर्गिराकानमवेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलां। स्वतः प्रशान्तोऽपि तदा हृदाशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः दधौ भवन्नाम युते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां श्रीनभिलक्षयन् धिया पुरामनाक्त्वक्मृतिवासना बलात् जुहाव नारायण नामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुराभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमे। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृतिः क्यु विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। स्मृतिभृतिभ्या विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तति द्वयि इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यतग्रही नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्य गौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं इति प्रभो त्वत्पुरुषा बभाषिरे। एतैरितैर्याम्य भटैरपासृते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयवृद्ध्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजोमिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं दधिताञ्च वधूमसिग्ने। तस्यात्मजा स्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः। नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्पृशिरनुग्रहमेव मेन। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वमूपः। त्वत्स्तोत्रवर्मितमजामुपैन्द्रवाचौ देवत्वदीयमहिमा खलु सर्वचैत्रः। प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुख्यतव षष् सङ्घैरमुह्यतवशस्तव माययासौ। तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवम्। कस्यास्मि पुत्र इति तस्य गिरा विमोहम्
त्यक्त्वा त्वदर्चनविधौ निपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारददोत्थ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभवतद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार उद्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्गकृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्यवम निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधे भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरन्ध्रवधोत्यतापि तान् प्रत्युदेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम् हिरण्याक्षे पौत्रि प्रवरवपुषा देव भवता हते शोकक्रोधक्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरल्लब्ध्वा तृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निद्रादहरत दिवं त्वामगनयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तद्धरितहृदये सूक्ष्मवपुषा न तन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् धिया यातं मत्वा स खलु जितकाशीनिववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापानेरधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयिरतिं ततस्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यन्तव चरणदास्यन्निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तं चासाविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परपृष्ठेऽथ तनये भवत्भक्तिपर्यामभगदितपर्याकुलधृतिः गुरुभ्यो रोषित्वा सगजमतिरस्येत्यभिविदन् वधोपायानस्मिन् यतनुत भवत्पाय शरणीम् सशूलैराविद्धस्सु बहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परिमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्कावृष्टं स पुनरतिदुष्टोऽस्य जनकः गुरुक्त्या तद्गीहि किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयात् भवद्भक्ते तत्त्वम्
भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकपालोदिति सुतः अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपातचलितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासम्भ्रम्भिणि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युत्भ्रान्तचित्ते सुरे विस्फुर्दद्धबलोग्ररोमविकसत्पर्ष्मा समाजृम्भथाः तप्तस्वर्णसवर्णघूर्णदतिरूक्षाक्षं सटाकेसरप्रोत्कम्पप्रणिकुम्बिताम्बरमहो जीयातवेदौ वपुः व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमहादंष्ट्रायुगाड्डामरम् उत्सर्पत्वलिभङ्गभीषणहनु ह्रस्वस्थवीयस्तरग्रीवं पीवरदोषतोद्गतसुनखः क्रूरांशुदूरोल्बणम् व्योमोल्लङ्घि घनाघनोपमघनप्रध्वाननिर्धावितस्पर्धालुप्रकरन्नमामि भगवत् भवतस्तन्नारसिंहौ वपुः नूनौ विष्णुरयन्निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधृता दौर्भ्याभृतभ्याममुम् वीरो निर्गलितोऽथ कट्कफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोऽद्यतन्त्वामहो भ्राम्यन्तन्दिति चाधमं पुनरपि प्रोद्गृह्य दोर्भ्याञ्जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगलद्रक्ताम्बुवत्थोत्सवम् पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमत्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पितां भुदिकुलव्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वामध्ये सभमिद्धकोपमुषितं दुर्वारगुर्वारवम् अभेतुन्न शशाककोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्थोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निधवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीयाभितश्रुत्यत् श्रुत्यन्तस्फुटगीत सर्वमहिमन्नद्यन्तशुद्धा कृते
तत्तादृङ् निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घये प्रह्लादप्रिय हे मरुत्पुरपदे सर्वामयात् पाहि माम्। इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्त्वा चन्द्रनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तेन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोदेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथभूयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्ति दोषि स्वकानाम् त्वत्सेवाया वैभवाद्दुर्निरोधं युध्यन्तं तन्वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नग्राक्रान्तं हस्तिवर्यौ व्यथास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैनाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्षीरूढः प्रेक्षितो भूः पुरस्तात् हस्तेन्द्रत्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नग्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन्मुक्तशापे च हस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतत् वृत्तं त्वाञ्चमाञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने पूर्वामतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतां शजानां शापेन प्रतितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यै सुतमहिमा चिरं ददानिं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादिदिशकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवति दानवैः सुरौघे मन्थानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् वदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय धृतमथ वासुकिवरत्नां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करासुरारीन् शुद्धाध्रौ शुभित
जलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषि प्राणैषि कमठतनुं कठोरपृष्ठं वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति गदाधराधरेन्द्रे निर्मेथोद्धृढमिहि सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवर्ष्यं परिशमयन्न बिवृधस्रान् उद्दामभ्रमलजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनूरुपातपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववेवारिवाहाः प्रावर्षन्नमगरान्न दैत्यसङ्खान् उद्भ्राम्यद्बहुदीप्तिमिचक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्णसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् ते श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमदने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च करलन्तरनालनं पुरस्ताज्जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृशशून्यथा स्त्रिधावन् हयरत्नमभूथवेबरत्नम् द्युतरुश्चापसरः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यतारे सकलोपहृताभिषेचनीयैः ऋषयस्त्वां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपादिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचैलहारप्रमुखैस्तामराधयोन्मभूषन् वरणस्त्रजमातभृङ्गनादां दधती सा कुतकुम्भमन्दयाया पदशिञ्जितमञ्जुना पुरा त्वं कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यदनापि दिव्यमाला पुरसादरसा ममानिथैनां भुवनानां जननीमनन्यभावाम् त्वदुरो विलसत्तदीक्षणश्रिये परिभृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमाददानीं मदयन्ति खलु वारिणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्ति वर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ
एकोनत्रिंशतितमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु हैतेषु दानशरणाननुनीय देवान् सद्यस्तिरोदधि तदेव भवत्प्रभावात् बुद्ध्यस्त्वयूथ्यकलहादिति च बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रत्ययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यार्भूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः एत्यालपन्नपि सुविश्वसितानतानीः मोदात्सुधा कलशमेषु ददत्सु सा त्वम् दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समता सुधान्ताम् अस्मास्वियं प्रणयिनीत्यशुरेषु धेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधव्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविलासीः त्वं कालनेमिमथमालिमुखाञ्जगन्धः शक्रो जघान बलिझम्बफलान् सभाकान् शुष्कार्धदृष्करवधेन मुचौ च लूने फेनेन नारदगिरान्यरुणोरनन् त्वाम् योषावपुर्धनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समङ्गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतन् त्वमथोतिरोधाः आरामसी मनिषकन्दुकघातलीला लीला यमाननयनाङ्कमणिं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसना मनो भूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवती मुपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमवात निकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनं शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रातिदर्शनवशाददितिर्विषन्ना तं काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं ददुदिदं हि पयोव्रताख्यं सा द्वादशाहमचरत्वयि भक्तिपूर्णा तस्या बधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् कोऽप्यम् अधीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वन्तक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयादिभृदर्च्यमानः
ते दीप्यमानवपुरीशकृताग्निकार्यक त्वं प्रास्थिता बलिगृहं प्रकृता प्रकृताश्वमेधं गात्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुं तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगीडुकोऽयमुदिशुक्रमुखैः शशङ्के आनीतमाशु भृगभिर्मखसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृते परिणिज्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्बिजेषु विश्वासतोऽनुददिदन्दिदिचोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्पौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 31तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीन् वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योच्छेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथत्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन् यस्माद्दर्पा त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासावगमददर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितोऽपिष्टपैर्नापि दुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथ तोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वं निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुक्षुरिसयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृथदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रन्निजपदगदं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते खेचरैरुत्सवेऽस्मिन् भेरी निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मा यौ वसति पुरतो यद्वशात् प्रार्जिता स्मः किव्वो युद्धैरिति बलिगिरा तीर्थपातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः तार्तीयीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्ववीत्वाम् दर्पोक्षित्यै विहितमः किलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्
मत्सायुज्यं भज च पुनरित्यन्वगृह्णावलिन्तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरातोदितकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयत् तदानीं कराञ्जलौ संज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्येमुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं पापीं सरशानशिषे विभो त्वं रोगप्रभावाद्भवताज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद्घूर्णमानः शरणय्ययौ त्वाम् हरान् त्वदादेशकरीमवाप्तां नौरूपिणे मारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेरा विरभूर्महीयान् झषाकृते योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोर्वरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतं भूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वैषमग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सत्त्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् विदेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तौ वृतश्च सनिपेन परार्तिशीलः मन्दं जगामयमुना नियमान् विधास्यन् राज्ञाथ पारनमुहूर्तसमाप्तिखेदात् वारैव पारनमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य निपतिर्न पदा च कम्पे त्वत्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते
कृत्यानलं शलभयन्मुनिवन्वधावेत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिन्नमन्तम् प्रोचे भवानः मृषेननु भक्तदासः ज्ञानन्तपश्च नियनान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्रमसावनौषीत् चक्रे गते मुनिरदाथ किलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमा समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानन्नाम त्रयश्चत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुस्त्रिंशत्तमं दशकं श्रीरामचरितवर्णनम् गीर्वाणैरथ्यमानो दशमुखनिधनं कोशले शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्स्माभृते पायसाग्र्यम् तद्भुक्त्या तत्पुरन्ध्रीष्वपि तिसृषु समञ्जातगर्भासु जातः रामस्त्वल्लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना कोदण्डे कौशिकस्य क्रतुवरमुवितुल्लक्ष्मणेनानुयातः यातो भूस्तातवाचा मुनिकथितमनुद्वन्द्वशान्ताध्वखेदः प्राणान्त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वा स्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पथिपदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा प्राच्यं प्रातिष्ठता स्वन्त्रिभिरपि च समं भ्रातृवीरैः सदारैः आरुन्धानेरुषान्धे भृगुकुलतिलके सङ्क्रमय्यस्वरेजः याते यातोऽस्ययोध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासम् तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या तातोऽज्ञायातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतोरतिसुखमवशश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्त्वाम्भुतस्मै निदधिथ भरते पातु कामेदिनीं च हत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यौ विराधं सुगतिमकलयश्चारुभोषारभङ्गे नत्वागस्त्यं समस्ता शरनिकरसपत्रा कृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यशापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृतः वीक्ष्य भूयो जटायुं मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्यावधूट्या प्राप्ता या शूर्पणख्या मदनजलधृतेरर्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासां
दृष्ट्वैनामृष्टचित्तं करमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशनव्ययुतसमधिकांस्तक्षणाद्दक्षतोष्मा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीशमाया सारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्माया क्रन्दनिर्यापितभवदनुजां रावणस्तामहर्षित् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्त्वद्वधोपायलाभात् भूयस्तन्वी विचिन्वन्न हृतदशमुखस्त्वद्वधूमध्वदेनेत्युक्ता या ते जटायौ दिवमथ सुहृदः प्रातनो प्रेतकार्यम् गृह्णानन्तं कबन्धं जगनितशबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश इति श्रीमन्नारायणीये श्रीरामचरितवर्णनं नाम चतुस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चत्रिंशत्तमं दशकं श्रीरामचरितवर्णनम् नीतः सुग्रीवमैत्रेन् तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथयुगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोद्यतमतुलबलौ वालिनौ व्याजवृत्त्या वर्षावेलामनैषेर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहिता वाहिनीं ताम् रक्षानावीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणायावनं राम सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुर्जव सम्पाति सम्पाति वाक्यप्रोतीर्णार्णोधिरन्तर्नगरि जनकजा वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुत्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान्मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदातिप्रबलकपिचमू चक्रविक्रान्तभूमे चक्रोभिक्रम्य पारे जलधिनिशिचरेन्द्रानुजा श्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोषप्रास्ताग्नेयास्त्रतेजः सदु सदुदधिगिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरूपाहृतगिरिनिकरैः सेतुमाधाप्ययातः यातून्यामर्द्यदंष्ट्रा नखशिखरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परौ क्षिप्रमं शक्रजेत्रा वेगानागात्रबद्धः पदगपतिगरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्तिप्रकृतिगलदसुर्वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनकृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिलचमू भक्षिणौ व्यक्षितोस्त्वं गृह्णञ्जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् वेदश्रेणीवरो जीवितसमरमृतैरक्षतैरिक्षसङ्घैः लङ्काभर्त्रा च साकन्निजनगरमगा सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः
मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवननिशिचरं प्रार्थय शूद्रपाशम् तावत् वाल्मीकिगेहे कृतवसतिरुपासूत सीतासुतौ ते वाल्मीके स्वत्सुतोद्गापितमधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामेशितिमविशदसौ पञ्चकालार्थितो भूः हेतो सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः सा कन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमात्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्य जनमपि भवेत् कामधर्मातिसक्त्या नो चेत् नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् इति श्रीमन्नारायणीये श्रीरामचरितवर्णनं नाम पञ्चत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षट्त्रिंशत्तमं दशकं परशुरामावतारवर्णनम् अत्रे पुत्रतया पुरात्ममनसूयायां हि दत्ताभिदः जातः शिष्यनिबन्धतन्द्रितमना स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हे हयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथ स्वेनैव चान्देवधम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मत्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरथाः सम्मदम् लब्धां नायगनश्चतुर्दश वया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया तातान्यातिगसोदरैः सममिमान् छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान् पित्रा मातृमुदेस्तवा हृतवियद्धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिम् लब्ध्वा तत्परशुं तदुक्ततनुजच्छेदी महास्रादिकम् प्राप्तो मित्रमथा कृतव्रनमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतोऽर्जुनः सुरगवे सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः काङ्केतृं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिप्राणक्षेप सरोषगोहतचमूचक्रेण वत्सो हृतः शुक्रो जीविततातवाक्यचलितक्रोधोऽथ सख्या समम् बिभ्रध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुताः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवहैर्व्याजृम्भितायो गद्योधनः व्याजृम्भितायो धनः सद्यस्त्वक्तकुठारबाणविदलन् निःशेषसैन्योत्करः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापदद्धेहयः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्तास्त्रन्निरुन्धन्नमुम्
चक्रे त्वय्यथ वैष्णवेऽपि विपले बुद्ध्वा हरिं त्वामुदा ध्यायन्तञ्चित सर्वदोषमवधि सोगात् परन्ते पदम् भूयो मर्षितहेहयात्मजगणैस्ताते हते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृता विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन्निः क्षत्रिया मेदिनीम् तातो जीवनकृन्नृपालककुलं त्रिसप्तकृत्वो जयन् सन्तर्प्याथ समन्तपञ्चकमहारक्तह्रदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुन्निकनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्र भूभृति तपस्तन्वन् पुनर्मज्जिता गोकर्णावधि सागरेण धरणे दृष्ट्वार्तितस्तापसैः द्यातेष्वाशधृतानलास्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगपते वातेश संरक्ष माम् इति श्रीमन्नारायणीये परशुरामावतारवर्णनं नाम षट्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।